च मङ्गलानि अचिन्तयुम् आकङ्कमानसुत्थानं ब्रूहि मङ्गलमुत्तमं ब्रूहि मङ्गलमुत्तमम्। असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमं एतं मङ्गलमुत्तमं। पतिरूपदेशवासो च कुप्पे जगत् पुण्यता अत्थसम्मा परिधि च एतं मङ्गलमुत्तमं एतं मङ्गलमुत्तमं। बहुसच्चं च सिप्पं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमं एतं मङ्गलमुत्तमं। मातपितु उपट्ठाना पुत्रधारस्तसङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं एतं मङ्गलमुत्तमं। दानं च धम्मचर्या च यातकानं च सङ्गहो अनवज्यानि कम्मानि एतं मङ्गलमुत्तमं एतं मङ्गलमुत्तमम्।